समीहेत युक्तं तत्प्राणधारणं तत्त्वं विमृश्यते तेन तद्विज्ञाय विमुच्यते। यदृच्छयोपपन्नान्नम् अद्याच्छ्रेष्ठं मुतापरं तथा वास्तस्तथा शय्यां प्राप्तं प्राप्तं भजेत् मुनिः। आहारार्थं समीहेत युक्तं तत्प्राणधारणं तत्त्वं विमृश्यते तेन तद्विज्ञाय विमुच्यते। यदृच्छयोपपन्नान्नम् अद्याच्छ्रेष्ठं मुतापरं तथा वास्तस्तथा शय्यां प्राप्तं प्राप्तं भजेत् मुनिः। आहारार्थं समीहेत युक्तं तत्प्राणधारणं तत्त्वं विमृश्यते तेन तद्विज्ञाय विमुच्यते। यदृच्छयोपपन्नान्नम् अद्याच्छ्रेष्ठं मुतापरं तथा वास्तस्तथा शय्यां प्राप्तं प्राप्तं भजेत् मुनिः। आहारार्थं समीहेत युक्तं तत्प्राणधारणं तत्त्वं विमृश्यते तेन तद्विज्ञाय विमुच्यते। यदृच्छयोपपन्नान्नम् अद्याच्छ्रेष्ठं मुतापरं तथा वास्तस्तथा शय्यां प्राप्तं प्राप्तं भजेत् मुनिः। आहारार्थं समीहेत युक्तं तत्प्राणधारणं तत्त्वं विमृश्यते तेन तद्विज्ञाय विमुच्यते। यदृच्छयोपपन्नान्नम् अद्याच्छ्रेष्ठं मुतापरं तथा वास्तस्तथा शय्यां प्राप्तं प्राप्तं भजेत् मुनिः। आहारार्थं समीहेत युक्तं तत्प्राणधारणं तत्त्वं विमृश्यते तेन तद्विज्ञाय विमुच्यते। यदृच्छयोपपन्नान्नम् अद्याच्छ्रेष्ठं मुतापरं तथा वास्तस्तथा शय्यां प्राप्तं प्राप्तं भजेत् मुनिः। आहारार्थं समीहेत युक्तं तत्प्राणधारणं तत्त्वं विमृश्यते तेन तद्विज्ञाय विमुच्यते। यदृच्छयोपपन्नान्नम् अद्याच्छ्रेष्ठं मुतापरं तथा वास्तस्तथा शय्यां प्राप्तं प्राप्तं भजेत् मुनिः। आहारार्थं समीहेत युक्तं तत्प्राणधारणं तत्त्वं विमृश्यते तेन तद्विज्ञाय विमुच्यते। यदृच्छयोपपन्नान्नम् अद्याच्छ्रेष्ठं मुतापरं तथा वास्तस्तथा शय्यां प्राप्तं प्राप्तं भजेत् मुनिः। आहारार्थं समीहेत युक्तं तत्प्राणधारणं तत्त्वं विमृश्यते तेन तद्विज्ञाय विमुच्यते। यदृच्छयोपपन्नान्नम् अद्याच्छ्रेष्ठं मुतापरं तथा वास्तस्तथा शय्यां प्राप्तं प्राप्तं भजेत् मुनिः। आहारार्थं समीहेत युक्तं तत्प्राणधारणं तत्त्वं विमृश्यते तेन तद्विज्ञाय विमुच्यते। यदृच्छयोपपन्नान्नम् अद्याच्छ्रेष्ठं मुतापरं तथा वास्तस्तथा शय्यां प्राप्तं प्राप्तं भजेत् मुनिः। आहारार्थं समीहेत युक्तं तत्प्राणधारणं
तत्त्वं विमृश्यते तेन तद्विज्ञाय विमुच्यते। यदृच्छयोपपन्नान्नम् अद्याच्छ्रेष्ठं मुता परं तथा वास्तस्तथा शय्यां प्राप्तं प्राप्तं भजेत् मुनिः। आहारार्थं समीहेत युक्तं तत्प्राणधारणं तत्त्वं विमृश्यते तेन तद्विज्ञाय विमुच्यते। यदृच्छयोपपन्नान्नम् अद्याच्छ्रेष्ठं मुता परं तथा वास्तस्तथा शय्यां प्राप्तं प्राप्तं भजेत् मुनिः। आहारार्थं समीहेत युक्तं तत्प्राणधारणं तत्त्वं विमृश्यते तेन तद्विज्ञाय विमुच्यते। यदृच्छयोपपन्नान्नम् अद्याच्छ्रेष्ठं मुता परं तथा वास्तस्तथा शय्यां प्राप्तं प्राप्तं भजेत् मुनिः। आहारार्थं समीहेत युक्तं तत्प्राणधारणं तत्त्वं विमृश्यते तेन तद्विज्ञाय विमुच्यते। यदृच्छयोपपन्नान्नम् अद्याच्छ्रेष्ठं मुता परं तथा वास्तस्तथा शय्यां प्राप्तं प्राप्तं भजेत् मुनिः। आहारार्थं समीहेत युक्तं तत्प्राणधारणं तत्त्वं विमृश्यते तेन तद्विज्ञाय विमुच्यते। यदृच्छयोपपन्नान्नम् अद्याच्छ्रेष्ठं मुता परं तथा वास्तस्तथा शय्यां प्राप्तं प्राप्तं भजेत् मुनिः। आहारार्थं समीहेत युक्तं तत्प्राणधारणं तत्त्वं विमृश्यते तेन तद्विज्ञाय विमुच्यते। यदृच्छयोपपन्नान्नम् अद्याच्छ्रेष्ठं मुता परं तथा वास्तस्तथा शय्यां प्राप्तं प्राप्तं भजेत् मुनिः। आहारार्थं समीहेत युक्तं तत्प्राणधारणं तत्त्वं विमृश्यते तेन तद्विज्ञाय विमुच्यते। यदृच्छयोपपन्नान्नम् अद्याच्छ्रेष्ठं मुता परं तथा वास्तस्तथा शय्यां प्राप्तं प्राप्तं भजेत् मुनिः। आहारार्थं समीहेत युक्तं तत्प्राणधारणं तत्त्वं विमृश्यते तेन तद्विज्ञाय विमुच्यते। यदृच्छयोपपन्नान्नम् अद्याच्छ्रेष्ठं मुता परं तथा वास्तस्तथा शय्यां प्राप्तं प्राप्तं भजेत् मुनिः। आहारार्थं समीहेत युक्तं तत्प्राणधारणं तत्त्वं विमृश्यते तेन तद्विज्ञाय विमुच्यते। यदृच्छयोपपन्नान्नम् अद्याच्छ्रेष्ठं मुता परं तथा वास्तस्तथा शय्यां प्राप्तं प्राप्तं भजेत् मुनिः। आहारार्थं समीहेत युक्तं तत्प्राणधारणं तत्त्वं विमृश्यते तेन तद्विज्ञाय विमुच्यते। यदृच्छयोपपन्नान्नम् अद्याच्छ्रेष्ठं मुता परं तथा वास्तस्तथा शय्यां प्राप्तं प्राप्तं भजेत् मुनिः।